प्रजापते। इन्द्राय स्वाहा। इदम् ॐ इन्द्राय स्वाहा। इदम् इदम् इन्द्राय। ॐ इन्द्राय स्वाहा। ॐ इन्द्राय स्वाहा। इदम् इन्द्राय। ॐ इन्द्राय स्वाहा। ॐ इन्द्राय स्वाहा। इदम् इन्द्राय। ॐ इन्द्राय स्वाहा। ॐ इन्द्राय स्वाहा। इदम् इन्द्राय। ॐ चल लागलं। हा। ॐ अग्नये स्वाहा। ॐ अग्नये स्वाहा। इदम् अग्नये। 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 चल लागलं। ॐ सोमाय स्वाहा। ॐ सोमाय स्वाहा। अगरबत्ती। सोमाय। ॐ सोमाय स्वाहा। इदं सोमाय। ॐ सोमाय स्वाहा। इदं सोमाय। ॐ सोमाय स्वाहा। इदं सोमाय। एहिमे नहि दियौ तीन। अगले ॐ त्वन्नो तन्नो अग्ने अग्ने वरुणस्य वरुणस्य विद्वान् देवस्य विशिष्टाः ओते मेल नहि छै, भाजियो कुटल जेतै। से स्वाहा इदम अग्नि अग्नि स्वाहा स्वाहा इदम अग्नि वरुणाभ्याम इदम् अग्नि वरुणाभ्याम। ओम तन्नो अग्ने अग्ने अवमो अवमो भवति भवति नेदिषु नेदिषु अस्या अस्या उदसु उद्वसु यष्टु इष्टु अव अव यक्व यक्ष्व नो नो वरुणग्मम वरुणग्मम रराणो ररारो रराणो ररानो गृहे गृहे त्रिदिप त्रिदिप मम सुहुवो एतय एक गोटा एतय, एक गोटा एतय, एक गोटा एतय। स्वाहा स्वाहा इदम एक गोटा एतय। अग्नि वरुणाभ्याम अग्नि वरुणाभ्याम आया आया अस्या अस्या अग्ने अग्ने अस्य अस्य नभि नभि स्वस्ति स्वस्ति स्वास्य कास्य वरुण वरुण ये ये सहस्रमे सहस्रं यज्ञा यज्ञा पासा पासा देवता देवता महन्तः महन्तः देवी देवी अन्नो अन्नो आद्य आद्य सवितोत सवितोत विष्णु विष्णु विश्वे विश्वे मुक्षन्तु मुक्षन्तु मरुतः मरुतः स्वर्गाः स्वर्गाः स्वाहा स्वाहा इदं इदं वरुणाय वरुणाय इदं वरुणाय सवित्रे सवित्रे विष्णवे विष्णवे विश्वेभ्यो विश्वेभ्यो देवेभ्यो देवेभ्यो मौद्भ्यः मातभ्यः स्वर्गे स्वर्गे भ्यः स्वर्गे भ्यः पर दिए ना। हाँ, आप लिखिए। ओम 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 उदु ओम तम तम वरुण वरुण पास पास मस्मद मस्मद माधवं माधवं वी we मध्य मध्य त्वम त्वम अथाय अथाय तथा तथा वयमा वयमा नित्ये नित्ये व्रते व्रते तावा तावा नागसो नागसो अदिते अनिते श्याम श्याम स्वाहा कमी कर देबो, कमी कर वरुणाय। हाँ, कमे कमे। ओम ओम भो स्वाहा भो स्वाहा इदं इदं भो ओम भो स्वाहा ओम भो स्वाहा इदं इदं भो भोः ओम भो स्वाहा भो इदं स्वाहा भो इदं भो ओम भो स्वाहा ओम इदं भो भो स्वाहा एक कर इदं दियौ। भो भुवः स्वाहा ओम भो स्वाहा इदं भोः ओम भुवः ओम भो स्वाहा इदं भोः ओम भुवः स्वाहा ओम भो स्वाहा इदं भोः ओम भुवः ओम भो स्वाहा ओम इदं स्व भुवः स्वाहा ओम इदं स्वः स्वः स्वाहा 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 इदं इदं स्वः स्वः ओम स्वः ओम स्व स्वाहा स्वाहा इदं इदं स्वः स्वः ओम ओम स्वः स्व स्वाहा स्वाहा इदं इदं स्वः स्वः ओम स्वः स्वाहा स्वाहा इदं स्वः चार भागे ओम ओम भूर्भुवः भूर्भुवः स्वः स्वाहा स्वः इदं भूर्भुवः इदं ओम भूर्भुवः भूर्भुवः स्वः स्वाहा ओम इदं भूर्भुवः भूर्भुवः स्वः स्वाहा ओम इदं भूर्भुवः भूर्भुवः स्वः स्वाहा ओम भूर्भुवः स्वः स्वाहा ओम इदं भूर्भुवः स्वः स्वाहा ओम इदं भूर्भुवः भूर्भुवः स्वः स्वाहा इदं भूर्भुवः। आप लिया आप लिया आक आक चलो आक घीम लगाओ ओम ओम आकृष्णे रजसा वर्तमानो मुक्तं मर्त्यं च देवो हिरण्यरथिनां देवो पश्यानि पश्यन् सूर्याय सूर्याय स्वाहा। स्वाहा। आब ओकरा पलास लिअ। हे य, ओम पलास हे य छै। ओम इमं। इमं देवा अस पत्नग्वं सुभद्रं महते छत्राय महते ज्येष्ठाय महते जान्वाजे इन्द्रियाय इमं मुख्य पुत्रं मस्ये एक भूमि राजा राजा अस्माकं अस्माकं ब्राह्मण राजा सोमाय स्वाहा। ओम अग्नि अग्नि मूर्धा मूर्धा दिवः ककुत्पति पृथिव्या अयम अयम अपा अपा ग्वं रेता रेता ग्वं श्रीन्वती श्रीन्वती पूजाय स्वाहा पूजाय स्वाहा। ओम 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 उद उद बुधस्वाग्ने प्रति जागृहे त्वमिष्ट पूर्ते सद्गुं सृजेथा मयं च अस्मिन् सदस्ते अद्युत रश्मिना यजमानस्य बुधाय स्वाहा बुधाय स्वाहा। पीपर नहीं पीपर टाउन के लिए। ओम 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 बृहस्पति बृहस्पति अति यदर्य आहार मद्विभाति ऋतु जन्मनेषु यदि यदि दयच्छ दयच्छ वस वस रीत रीत प्रजात प्रजात तदस्मासु द्रविणेहि चित्रम् ओम ओम बृहस्पतये बृहस्पति स्वाहा। स्वाहा। बोल ओम ओम अनाथ अनाथ परिश्रुतो परिश्रुतो रसं ब्रह्मण भय पिबत छत्रं पयः सोमं सत्य इन्द्रे विपान नागवं शुक्र मन्धस इन्द्र अस्येन्द्र इदं पयो अमृतं मधु मधु शुक्राय ॐ स्वाहा। शुक्राय स्वाहा। ओम ओम शं नो देवी रभिष्टय आपो भवन्तु प्रीतये संयोरवे भवन्तु ओम शनिश्चराय शनिश्चराय स्वाहा। अगला पता ओम ओम कया एक दिस मुड़ी क्या लगे लावा ना एक हाथ सरिया दे। लकड़ी भरपूर है।